पुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः। अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। इतीदं कीर्तितं यस्य विष्णोरमिततेजसः। त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे। भूतसर्पपिशाचादिभयं नास्ति कदाचन। अपुत्रो लभते।